तो व्याकरणे प्रकृतिशब्दः स्वभाववाचकत्वेनापि विवेचनं कृतं वर्तते, विवेचितमस्ति। अतः अत्र प्रकृतिशब्दः स्वभाववाचकः। उदाहरणमस्ति प्रकृत्या चारुः। अत्र प्रकृतिसम्बन्धिचारुत्ववान्, स्वभावसम्बन्धिचारुत्ववान् अर्थात् सौन्दर्यमस्ति तस्यां व्यक्तौ, किन्तु तच्च सौन्दर्यं स्वभावस्य वर्तते न तु शरीरस्य। अतः प्रकृत्या प्रकृतिसम्बन्धिचारुत्ववान् अस्मिन् अर्थे यत्र षष्ठी विभक्ति प्राप्ता तां षष्ठीं विभक्तिं प्रबाध्य अनेन वार्तिकेन तृतीया विभक्तिः क्रियते। प्रकृतिगण पठिते प्रकृतिरेव शब्दे, अतः प्रकृत्या चारुः। द्वितीयम् उदाहरणमस्ति प्रायेण याज्ञिकाः। तो प्रायेण याज्ञिकः इत्यत्र प्रायः शब्दः बहुलवाचकः। बहुलरूपार्थस्य विपुलरूपार्थस्य वाचकः विद्यते अत्र प्रायशब्दः। अतः अत्रापि प्रायेण याज्ञिकः इत्यत्रापि प्रायपदे प्रकृत्यादिभ्यः उपसंख्यानम् अनेन वार्तिकेन तृतीया विभक्तिः जाता। एवमेव गोत्रेण गार्ग्यः, गोत्रसम्बन्धी गार्ग्यवान्, गोत्रसम्बन्धी गार्ग्यवान् इत्यर्थः भवति। अत्रापि गोत्रेण गार्ग्यः इत्यत्र अनेनैव वार्तिकेन तृतीया जाता। अथ च समेन एति विस्मेन एति। अत्र हि इण धातोः लट्लकारस्य प्रथमपुरुषेकवचनस्य इदं रूपमस्ति एति इति। तो विषमपदार्थस्य अथवा समपदार्थस्य इण धात्वर्थे अन्वयः। इण धात्वर्थे अन्वयसत्वेन समपदार्थस्य विषमपदार्थस्य च इणधात्वर्थे अन्वयसत्वेन क्रियाविशेषणानां कर्मत्वम् एकत्वं क्लीवत्वं च इत्यनुशासनेन अत्र द्वितीया विभक्तिः प्राप्ता। तां द्वितीया विभक्तिं प्रबाध्य अत्र अनेन वार्तिकेन तृतीया विभक्तिः जाता। समेन एति विस्मेन एति। एवमेव द्विद्रोणेन धान्यं क्रीणाति। अत्रापि द्विद्रोण धान्य पदार्थयोः यः सम्बन्धः तत् सम्बन्धध्वननाय अत्र षष्ठी विभक्तिः प्राप्ता। तां विभक्तिं प्रबाध्य अत्रापि तृतीया विभक्तिः भवति। एवमेव सुखेन याति अथवा दुखेन याति। अत्रापि याधात्वर्थक्रिया निरूपितं। याधात्वर्थे सुखस्य अथ च दुःखपदार्थस्य अन्वयः। याधात्वर्थक्रियायाम् अन्वयसत्वेन सुखदुःखपदार्थयोः याधात्वर्थक्रियायाम् अन्वयसत्वेन अत्र क्रियाविशेषणानां कर्मत्वमिति वार्तिकेन इत्यनुशासनेन अत्रापि द्वितीया विभक्तेः प्राप्तिर्भवति। तां प्राप्तां द्वितीया विभक्तिं प्रबाध्य अनेन वार्तिकेन तृतीया विभक्तिः जाता। सुखेन दुःखेन याति इति। अग्रिमं सूत्रं वर्तते दिवः कर्म च। दिवः कर्म च इति सूत्रम्। अस्मिन् सूत्रे साधकतमं करणम् इत्यनेन सूत्रेण साधकतमम् इति पदस्य अनुवृत्तिः भवति। सत्यनुवृत्तौ सूत्रार्थः जायते यद्दिवः साधकतमं कारकं कर्मसंज्ञं स्यात्। दिवः दिवधात्वर्थनिरूपिता या क्रिया तस्यां क्रियायां यः उत्कृष्टं तस्यां क्रियायां यत् उत्कृष्टं यस्मिन् उत्कृष्टम् उपकारकत्वं विद्यते तत्प्रातिपदिकात्
तृतीया विभक्ति अथ च द्वितीया विभक्ति भवति कर्म संज्ञा भवति दिवः कर्म च इति। अर्थात दिव धात्वर्थ जो क्रिया, उस क्रिया में, उस क्रिया की सिद्धि में जो प्रकृष्ट उपकारक है, उस प्रकृष्ट उपकारक की कर्म संज्ञा होती है। अब दिव जो धातु है, उस धातु के अनेक अर्थ हैं। दिव क्रीड़ा, बीजगीसा, गति, कांति इत्यादि अर्थे दिव धातु वर्तते। एवंच सामान्यतया सामान्येन सूत्रार्थः जातः दिवधात्वर्थ निरूपिताया क्रिया तस्याः क्रियायाः उत्पत्तौ यत् साधकतमं कारकं तस्मिन् साधकतमे कारके कर्म संज्ञा भवति, या तस्य साधकतम कारकस्य कर्म संज्ञा भवति कर्मत्वाच्च द्वितीया। यथा उदाहरणमस्ति अक्षान दीव्यति अक्षैः दीव्यति इति। अक्षान दीव्यति यदि दिवधातु अत्र क्रीडार्थे विद्यते, तो क्रीडात्मिका या क्रिया तस्याः क्रियायाः निष्पादने प्रकृष्टम् उपकारकत्वं वर्तते अक्षाणाम्। अतः अक्षाणां प्रकृष्टोपकारकत्वेन अत्र कर्म संज्ञा जाता, अथ च द्वितीया विभक्ति जाता अक्षान दीव्यति इति। यदा च कर्म च इति चकारात् अत्र कर्ण संज्ञा भी भवति, अतः अक्षैः दीव्यति इति। अस्मिन् सूत्रे एकः विचारः कृतः वर्तते। स च विचारः अयमस्ति यत् यथा वः धातुः वर्तते, वः धातुः यद्यपि सकर्मकः भारं वहति इत्यादि प्रयोगदर्शनात्, किन्तु एकः एव धातुः अर्थभेदात् सकर्मकोऽपि भवति अकर्मकोऽपि भवति। यथा सः एव वः धातुः नदी वहति भारं वहति। यदा नदी वहति अस्ति इति प्रयोगः, तदा वह धातुः अकर्मकः, भारं वहति इति प्रयोगे वह धातुः सकर्मकः। एक ही धातु अर्थभेद से सकर्मक भी होती है और अकर्मक भी होती है। जैसे वह धातु जब भारम के साथ है, भारम वहति धातु सकर्मक है, और नदी वहति में वह धातु अकर्मक है। तो जब अर्थभेदात् एकः एव धातुः सकर्मकः अकर्मकः उभयो भवति एकः धातुः, तदा अत्रापि दिव धातुः नानार्थकः दिव क्रीडा बीजगीसा इत्यादि अर्थे विद्यते। अतः यदा दिव धातोः पतनानुकूलो व्यापारः तदा अक्षान् पातयति। तो अक्षान् पातयति इत्यत्र दिव धातोः पतन रूपम अर्थम आदाय अक्षाणां कर्म संज्ञा भविष्यति। अक्षान् पातयति, अक्षान् पातयति अथवा अक्षान् दीव्यति, दिव धातोरेव पतनमर्थः। तो पातने अर्थे अक्षाणां कर्म संज्ञायाः सत्त्वेन अक्षान् दीव्यति इति प्रयोगः इति वाक्यं भवितुमर्हति। एवमेव यदा क्रीडति अर्थे दिव धातुः तदा अक्षैर्दीव्यति इति वाक्यं भवितुमर्हति। एवं रीत्या धातोः अर्थभेदात् अक्षैः दीव्यति अक्षान् दीव्यति इति उभयवाक्यानां साधुत्वं संभवति। अनेन सूत्रेण इदं उभयवाक्यानां साधुत्वं संभवति। भिन्न भिन्न सूत्रेणैव अस्य सूत्रस्य न किमपि प्रयोजनं प्रतिभाति। तो जब पतन अर्थ में अक्षैर्दीव्यति प्रयोग, अक्षान् दीव्यति प्रयोग होगा और क्रीडति अर्थ में अक्षैः दीव्यति प्रयोग होगा, तो दोनों को जब दोनों वाक्य प्रयोग भिन्न सूत्रों से ही साधु हो सकते हैं, तो फिर इस सूत्र की क्या आवश्यकता है इति प्रश्ने के आचार्येण उत्तरितं यत्
यदा दिव धातुः क्रीडति अर्थे एव विद्यते तदर्थे एव अक्षाणां कर्म संज्ञा करणाय इदं सूत्रं विद्यते। अस्य सूत्रस्य आवश्यकता तदानीन्तन काले एव अस्ति यदा अक्ष धातुः क्रीडति अर्थे विद्यते। क्रीडत्यर्थे एव अक्षाणां कर्म संज्ञा संपादनाय अस्य सूत्रस्य आवश्यकता विद्यते। अन्यथा भिन्नं भिन्नं अर्थम आदाय वाक्यानां तो साधुत्वं भविष्यत्येव, किंतु यस्मिन् अर्थे करण संज्ञा प्राप्ता तस्मिन्नेव अर्थे कर्म संज्ञा संपादनाय अस्य सूत्रस्य आवश्यकता। अक्षैर्दीव्यति अक्षान् दीव्यति इति। अग्रिमं सूत्रं वर्तते अपवर्गे तृतीया। अत्र पूर्वं विचारणीयम् अपवर्गः कः। तर्हि अपवर्गत्वं नाम फलप्राप्तौ सति क्रिया परिसमाप्तिः अपवर्गः। यतोहि अपवर्ग शब्दः मोक्षे रूढः। मोक्षः अपि मोक्षः अपि फलमेव, किंतु अत्र अपवर्ग शब्दः मोक्षरूपार्थस्य न बोधकः, किंतु पारिभाषिकः। सच पारिभाषिकः अस्ति। परिभाषा का विद्यते इति जिज्ञासायां क्रियायाः परिसमाप्तौ फलप्राप्तौ क्रियायाः परिसमाप्तिः। लोके दृश्यते कि जिस क्रिया को उद्देश्य करके, जिस फल को उद्देश्य करके क्रिया का विधान किया जाता है, उस फल की प्राप्ति के अनंतर क्रिया की भी परिसमाप्ति देखी जाती है। जैसे यदा कश्चित् जनः यत् फलम उद्देश्य या क्रिया विधीयते, तो तस्य फलस्य प्राप्ति अनंतरम तद प्राप्ति फलभूता या क्रिया तस्याः क्रियायाः पर्यवसानम् अपि क्रियते। मया अतिरतिक्रमणे च इति सूत्रव्याख्यान प्रसंगेपि कथितं यद अतिक्रमणं नाम किं, तो यत् फलम् उद्दिश्य क्रियायाः प्रारंभः तत् फलस्य प्राप्ति अनन्तरं यदि क्रियायाः परिसमाप्तिः भवति, क्रियायाः पर्यवसानं भवति चेत् अपवर्गः अर्थः भविष्यति। यदि क्रियायाः पर्यवसानं समाप्तिश्च न भविष्यति, न जनः क्रियते, तदा अतिक्रमण रूपः अर्थः प्रतीयते। अतः यत् फलम् उद्दिश्य या क्रिया विधीयते तत् फलस्य प्राप्ति अनन्तरं यदि क्रियायाः परिसमाप्तिः, क्रियायाः पर्यवसानं जायते चेत् अपवर्गः। अपवर्गे अर्थे तृतीया विभक्तिः भवति। कुत्र भवति, तो कालाध्वनोः रत्यंत संयोगे इत्यनेन संपूर्णं सूत्रम् अनुवर्तते। अर्थात अत्यंत संयोगे सति कालवाचकात् शब्दात् अथ च अध्वनवाचकात् शब्दात् तृतीया विभक्तिः भवति, किंतु क्रियायाः यत् फलं तत् फलस्य प्राप्ति सत्वे। यदि क्रियायाः यत् फलं तत् फलस्य प्राप्तिर्यदि न भवति तदा अपवर्गत्वं नास्ति। अपवर्गत्वाभावे तृतीया विभक्तिर्न भविष्यति। यथा उदाहरणं दत्तमस्ति, किमस्ति उदाहरणं, अन्हा क्रोशेन व अनुवाको अधीतः। अन्हा शब्दः अहन शब्दस्य तृतीयैकवचनस्य इदं रूपमस्ति अन्हा इति कालवाचकः। अतः अन्हा इत्यस्य स्थाने मास शब्दस्य नियोजनं करोतु। अर्थात्
मासेन अनुवाकः अधीतः। तो मासेन अनुवाकः अधीतः इत्यत्र अध्ययन क्रिया वर्तते। अस्मिन् वाक्ये क्रियावाचकं पदं क्रियाबोधकं पदं अधीति इति। तो अध्ययन क्रियायाः यत् फलं तत् फलस्य प्राप्तिः यदि 30 दिनात्मके काले 30 दिनात्मके मासात्मके काले भवति चेत तदा कालवाचकात् मास शब्दात् तृतीया विभक्ति मासेन अनुवाकः अधीतः। इसका तात्पर्य ये है कि जिस क्रिया का आरंभ कर रहे हैं उस क्रिया का जो फल है, अगर उस फल की प्राप्ति हुई है तब तो यहाँ वह अपवर्ग कहलाएगा और अपवर्ग होने पर तृतीया विभक्ति होगी। जैसे कि मासेन अनुवाकः अधीतः या अन्हा अनुवाकः अधीतः, तो मास शब्द ही संयोजन करिए, मासेन अनुवाकः अधीतः। अत्र यहाँ क्या है? अध्ययन क्रिया है और इस अध्ययन क्रिया का फल क्या है? ज्ञान हो जाना, अनुवाक का ज्ञान हो जाना। तो यदि 1 मास के अध्ययन से अनुवाक का ज्ञान हो गया और अध्ययन क्रिया समाप्ति हो गई तब तो यह अपवर्ग कहलाएगा। और यदि फल की प्राप्ति नहीं हुई तब तो यह अपवर्ग नहीं कहलाएगा। यही परिभाषा से ध्वनित होता है फल प्राप्तौ सति क्रियायाः परिसमाप्ति। अर्थात यत् फलम उद्देश्य या क्रिया विधीयते तस्याः क्रियायाः यत् फलम तत् फलस्य प्राप्ति सत्वे यदि क्रियायाः पर्यवसानं भवति तदा अपवर्गः। मासेन अनुवाकः अधीतः ये कालवाचक हुआ। अब क्रोसेन अनुवाकः अधीतः, क्रोश जो है अध्वनवाचक है। 1 कोश तक पढ़ा, उस पढ़ने से यदि जिस विषय का अध्ययन किया उसका ज्ञान हो गया तब तो फल प्राप्ति हुई और फल प्राप्ति के बाद क्रिया की समाप्ति हुई। यदि एक क्रोश तक अध्ययन तो करता रहा लेकिन उस अध्ययन से कोई फल नहीं निकला, यानी कुछ ज्ञान नहीं हुआ, तो वह जो है फल प्राप्ति नहीं कहलाएगा। और फल प्राप्ति नहीं हुई तो अपवर्ग नहीं होगा, अपवर्गत्वाभावात् तृतीया विभक्ति नहीं होगी। अतः क्रोशेन अनुवाकः अधीतः इत्यत्र अत्र अस्मिन् वाक्ये क्रियावाचकं पदम अधीति पदम अध्ययन क्रियायाः क्रोशेन सह यद्यपि संबंधः निरंतर संबंधः अत्यंत संयोगः, किंतु अध्ययन क्रियायाः यद फलमस्ति ज्ञानम तद ज्ञानम यदि अनुवाक विषयकम यद ज्ञानम तद ज्ञानम जातम चेत अपवर्गार्थः अपवर्गो भविष्यति। सत्य अपवर्गे अत्र तृतीया क्रोशेन अनुवाकः अधीतः। भवतु नाम यदा कश्चन जनः न हि मात्र एकस्मिन्नेव मासे अध्ययनं सम्पादितं किन्तु सम्पूर्णेऽपि वर्षे कस्यचित् विषयस्य अध्ययनं सम्पादितम्। संपूर्णे वर्षे अध्ययने जातेपि तस्य किमपि ज्ञानं न जातम्। तद अध्ययन से किम फलम जातम। 1 मास ही नहीं 1 वर्ष तक किसी विषय को पढ़ता रहा लेकिन पढ़ने से उसको कुछ भी नहीं आया। इस अध्ययन क्रिया का क्या कोई फल है? तो इस अध्ययन क्रिया का कोई फल नहीं है, क्योंकि अध्ययन क्रिया का फल है ज्ञान की प्राप्ति। तो यदि अपवर्गः अर्थः भविष्यति चेत तदा तो तृतीया भविष्यति, यदि अपवर्गः अर्थः न भविष्यति तदा तृतीया अपि न भविष्यति। अतएव उक्तम अपवर्गे किम
मासम अधीतो नायातः। नायातः इत्यस्य किं नायातः इति स्फोरणाय अर्थात फलं न जातं फलाभाव स्फोरणाय नायातः इति पदस्य उपादानं कृतं वर्तते अस्मिन् वाक्ये। मासम अधीते नायातः। नायातः अर्थात अध्ययन क्रियायाः यद फलमस्ति ज्ञानं तद ज्ञानस्य प्राप्तिः न जाता। अतः अत्र अपवर्गत्व नास्ति। अपवर्गत्वाभावात् तृतीया न जाता। किंतु कालात् कालवाचकस्य मास शब्दस्य अध्ययन क्रियया सह अत्यंत संयोगात् निरंतर संयोगात् कालाध्वनोरत्यंत संयोगे इत्यनेन सूत्रेण द्वितीया विभक्तिः अभवत्। मासम अधीतः अधीते नायातः इति। तो देखिए इस प्रत्युदाहरण से भी स्पष्ट है, नायातः इस पद का उपादान कर देने से कि क्रिया का जो फल है जब उस फल की प्राप्ति हो जाएगी तभी अपवर्ग, और प्राप्ति होने पर क्रिया की समाप्ति हो जाए तभी वो अपवर्ग कहलाएगा। तभी अपवर्ग मान करके तृतीया विभक्ति होगी, अन्यथा तृतीया विभक्ति नहीं होगी। मासम अधीतो मासम अधीतः नायातः। अपरम सूत्रम वर्तते सहयुक्ते अप्रधाने। अनेनापि सूत्रेण तृतीया विधीयते तृतीया क्रियते। युक्तः संबंधः अर्थात सहार्थः शब्दः अत्र नानुपूर्व्यः बोधकः किंतु सहार्थस्य बोधकः। सहार्थवाचकेभ्यः शब्देभ्यः एषां प्रातिपदिकानां संबंधः तस्मात् प्रातिपदिकात् तृतीया विभक्तिः भवति। कुत्र भवति? अप्रधाने। न प्रधानम अप्रधानम अथवा न प्रधानः अप्रधानः तस्मिन् अप्रधाने। अप्रधाने अर्थे सह सहार्थ सह पदस्य यः अर्थः समुदाय रूपः तदर्थवाचकेषु पदेषु यदा कस्यचित् प्रातिपदिकस्य संबंधः तस्मिन् प्रातिपदिके अप्रधाने तृतीया भवति। अर्थात सह शब्द का जो अर्थ अथवा स्वतः सा शब्द के साथ जिस प्रातिपदिक का संबंध है उस प्रातिपदिक से तृतीया विभक्ति होती है, किंतु अप्रधान में। किंतु अत्र विचारणीयः क्रियया सह द्रव्ययोः संबंधः भवति। द्वयोः द्रव्ययोः क्रियया सह संबंधः। गुणद्वयस्य च